शैलसुते सुरवरवर्षिणि दुर्धरधर्षिणि दुर्मुखवर्षिणि हर्षरते त्रिभुवनपोषिणि शङ्करदोषिणि कल्मषमोचनि घोररते धनुजनि रोषिणि दुर्मदशोषिणि दुःखनिवारिणि सिन्धुसुते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते जगदम्ब कदम्ब वनप्रिय वासविलास निवासरते शिखरि शिरोमणि तुङ्ग हिमालय शृङ्ग निजालय मध्यगते मधु मधुरे मधुकैटभ भञ्जनि कैटभ भञ्जनि रासरते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते कृतिमात्र निराकृत धूम्र विलोचन धूम्रसिके समर विशोणित बीज समुद्भव बीजलताधिक बीजलते शिव शिव शुम्भ निशुम्भ महावदर्पित भूत पिशाचपदे जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते कुण्डित मुण्ड गजाधिपते रिपु गज गण्ड विदारण चण्ड पराक्रम शौण्ड मृगाधिपते निज भुज दण्ड निपातित चण्ड निपातित मुण्ड भटाधिपते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते मंत्रेषु मूर्जन्तुहानादेररुभागस्म यत्र योगेश्वर कृष्णो यत्र वाक्तो धनुद्रः तत्र श्री विजयोर्भूते ध्रुवानी धर्मधर्मम सुते सकल कल्याणी वादनं यत्र यायते वनस्पतिर्भुवेर्दिव्ये नानागन्धैः समितमाग्रे सर्वदेवानां धूपोऽयं धूपमाग्रापयामि श्री गुरुभ्यो नमः हरि ओम् ओं देवीं वाचमदनयन्त देवास्तां विश्वरूपाः विश्वरूपाः पशवो वदन्ति सानो मन्दिरेषु मूर्जन्तुहाना देररुभागस्मा यत्र योगेश्वर कृष्णो यत्र वास्तो धनुद्रः तत्र श्रीविजयोर्भूते ध्रुवाणी धर्मधर्मम श्रुते सकलकल्याणी वाचनं यत्र यायते पुरुषत्वमे नित्यं व्रजामि शरणं वरे सर्वदा सर्वकार्येषु नास्तेषां मङ्गलं येषां हृदयस्थो भवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां कृतस्तेषां राघवः येषाम् इन्दिवर्ष्यां हृदे अक्षन्तरु कलशं प्रवेश नमस्कारं చేయండి लाभस्तेषां जयस्तेषां कृतस्तेषां राघवः येषाम् इन्दिवर्ष्यां हृदयस्थो जनार्दन आपदां महत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सुमुखश्चेकदन्तच्च कपिलो गजकर्णिका लम्बोदरच्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो एरन्वस्कन्दपुर्यः षोडशैतानि नामानि एप्पटे यादवे विद्यारम्भे विवाहेश प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्वरासुरैः सर्वविघ्नहस्तस्मै श्रीलक्ष्मीनारायणाभ्यो नमः उमामहेश्वराभ्यो नमः वाणीहिरण्यगर्भाभ्यो नमः शशिपुरन्दराभ्यो नमः अरुन्धती वसिष्ठाभ्यो नमः पीताम्बरधरं देहं विन्देहं रवनायकं सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः तमलपाकुतोని వాటర్ చేతిలో పోసుకొని కన్నులు రాసుకోండి కుడి చేతిలో పోసుకొని 3 సార్లు ఆ వాటర్ కన్నులు రాసుకోండి ఆచమ్య ప్రాణాయామ్య ఓం కేశవాయ స్వహ మీరు आचम्य प्राणायाम्यों केशवाय स्वाहा ओं नारायणाय स्वाहा ओं माधवाय स्वाहा ओं गोविंदाय नमः దేవుడు నుంచి అందుకుంటారు పంచ అది పక్క పెట్టండి ఓన్లీ దేవుడు आचम्य प्राणायाम्य ओं केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः विक्रमाय नमः वामनाय नमः
श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अदोक्षाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः पृथिव्याः मेनो वृष्णि कूर्मो देवता सिन्धुं सुरितानि दिग्निः तामग्निवर्णा तपसा ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं वारयानव्यो अस्मां स्वस्ति विरति दुर्गानि विश्वा ऊत्स पृथिवी बहुलानवुर्वी ववादोकाय तनया अशम्योः विश्वानि नो दुर्गाः जातवेदाः सिन्धुनानापदुरितादिवर्षि अग्ने अग्निवन्मनसा पुणानोऽस्माकं भोज्यविततनूनां ऋतनाजिदगुं सहमान उग्रमग्निगुं भुवेम परमाचिदस्तादु सनःपरुषदति दुर्गानि विश्वा नावेव सिन्धुं दुरितानि दिग्निः ताम् अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं वारयानव्यो अस्मां स्वस्ति विरति दुर्गानि विश्वा ऊत्स पृथिवी बहुलानवुर्वी ववादोकाय तनया अशम्योः विश्वानि नो दुर्गाः जातवेदाः सिन्धुनानापदुरितादिवर्षि अत्रे अग्निवन्मनसा पुणानोऽस्माकं भोज्यविततनूनां ऋतनाजिदगुं सहमानमुग्रमग्निगुं भुवेम परमाच्युतस्तादु सनःपरुषदति दुर्गानि विश्वा नावेव सिन्धुं दुरितानि दिग्निः ताम् अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं आज्ञायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् धन्यवर्णां भणे चन्द्रां जन्मये तस्य फलानि तपसानुदन्तु माह्यान्तरायच्छ बाह्यलक्ष्मी उपैतुमां देवसक कीर्तिच्च मणिनाथः प्रादुर्भूतो स्विराशेषिन् कीर्तिबुद्धिं ददातु मे शुद्धिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमासवृद्धिं च सर्वनिरुतमे गृहातु तच्छं होरारुणीमहे गातुं यज्ञाय गातुं यज्ञपथे दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु वेषजं शन्नो अस्तु दुरितदुरीह दुराशय दुर्मददानवदूत दुरन्तगते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते ऐ शरणागत वैरिवधूवरकीरवराभयदायकरे त्रिभुवनमस्तकशूलविरोधविरोधि कृतामलशूलकरे जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते कृतिमात्रनिराकृत धूम्रविलोचन धूम्रसिके समरविशोणित बीज समुद्भव बीजलताधिक बीजलते शिव
शिव शुम्भ निशुम्भ महावदर्पित भूत पिशाच पदे